भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत महापुराण स्कंध 6 अध्याय 1। श्री परीक्षिदुवाच। निवृत्तिमार्गः कथित आदौ भगवत यथा क्रमयोग उपलब्धेन ब्रह्मणा यद संश्रुतिः प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुने योषावलीन प्रकृतेः गुणसर्गः पुनः पुनः अधर्मलक्षणा नाना नरकाष्टानुवर्णिताः मन्वन्तरश्च व्याख्यात आद्यः स्वयंभुवो यतः प्रियव्रतोत्तान पदोः वंशस्तच्चरितानि च द्वीपवर्षसमुद्राद्रि नद्योद्यानवनस्पतीन् धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवराणां च यथेदम् असृजत् विभुः अधुनेह महाभाग यथैव नरः नानुग्रयात्तन्नाने यात्तन्मे व्याख्यातुमर्हसि। श्री शुक उवाच। न चेहि हैवापचितिं यथा हंसः कृतस्य कुर्यान्मनोक्तपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतः तिग्मयातनाः तस्मात् पुरैवाश्विः पापनिष्कृतौ यतेत मृत्युर्विपद्यतात्मना दोषस्य दृष्ट्वा गुरुं लाघवं यथा विषिचिकित्सेत रुजां निदानवित्। श्री राजोवाच। दृष्टश्रुताभ्यां यत् पापं जनान् अपि आत्मनो हितं करोति भूयो विवशः प्रायश्चित्तमथो कथं क्वचित् निवर्तते अभद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमथो पार्थं मन्ये कुञ्जरशौचवत्। श्री शुक उवाच। कर्मणा कर्मनिर्हारो न ह्यात्यन्तिक इष्यते अवद्विदधिकारित्वात् प्रायश्चित्तं विमर्शनम् नाश्नतः पथ्यमेवान्नं व्याधयोभिभवन्ति एवं नियम कृतराजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण समेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन वा देहवाग्बुद्धिजं धीरा धर्मज्ञाः श्रद्धान्विताः क्षिपन्त्यघं महदपि वेणुगुल्मविवानलः केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुन्वन्ति कार्त्स्येन निहारमिव भास्करः न तथा ह्यगवान् राजन् पूयेत तप आदिभिः यथा कृष्णार्पितप्राणः तत्पुरुषनिसेवया सदृचीनो ह्ययं लोके पन्थाः क्षेमो कुतो भयः सुशीलाः साधवो यत्र नारायणपरायणाः प्रायश्चित्त
तानि जीर्णानि नारायणपराङ्मुखं न निष्पुनन्ति राजेन्द्र सुरा कुम्भमिवापगाः सकृन्मनः कृष्णपदारविन्दयोः निवेशितं तद्गुणरागियैरिः न ते यमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि जीर्णनिष्कृताः अत्र च उदाहरन्ति इमम् इतिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्तं निबोध मे कान्यकुब्जे द्विजः कश्चित् दासीपतिरजामिलः नाम्ना नष्टसदाचारो दास्याः संसर्गदूषितः वन्द्यक्षैः कैतवैश्चौर्यैः गर्हितां वृत्तिमास्थिताः बिभ्रत्कुटुम्बम् अशुचिः यातयामास देहिनः एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन् नष्टासीत्यायुषः समाः तस्य प्रवयसः पुत्रा दश तेषां तु योवमः बालो नारायणो नाम्ना पितृश्चादयितो भृशं सबद्धहृदयस्तस्मिन् अर्भके कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशं भुञ्जानः प्रपिबन् खादन् बालकं स्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकम् स एवं वर्तमानोऽज्ञो मृत्युकाले उपस्थिते मतिं चकार तनये बाले नारायणाह्वये सपाशहस्तान् त्रीन् दृष्ट्वा पुरुषान् अतिदारुणान् वक्रतुण्डान् ऊर्ध्वरोम्ण आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लावितेन स्वरेणोच्चैः आजुहावाकुलेन्द्रियः निशम्य म्रियमाणस्य मुखतो हरिकीर्तनं भर्तुर्नाम महाराज पार्षदाः सहसा पतन् विकर्षतोऽन्तर्हृदयाद् दासीपतिमजामिलं यं प्रेष्यान् विष्णुदूता वारयामाशुरोजसा उचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः केयूयं प्रतिषेधारो धर्मराजस्य शासनं कस्य वा कुत आयाताः कस्मादस्य निषेधत किं देवा उपदेवाया यूयं किं सिद्धसत्तमाः सर्वे पद्मपलासाक्षाः पीतकौशेयवाससः किरीटिनः कुण्डलिनो लसत्पुष्करमालिनः सर्वे च नूत्नौ यशः सर्वे च नूत्नौ यशः सर्वे चारुचतुर्भुजः धनुर्निसङ्गासि गदा शङ्खश्चक्राम्बुजश्रियाः दिशो वितिमिरालोकाः कुर्वन्तः स्वेन तेजसा किमर्थं धर्मपालस्य किङ्करान्नो निषेधथ। श्रीशुक उवाच इति उक्तेयं दूतैस्ते वासुदेवोक्तकारिणः तान् प्रत्युचुः प्रहस्येदं मेघनिह्रादया गिरा। श्रीविष्णुदूता ऊचुः
यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूतधर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं कथं स्वीक्रियते दण्डः किं वास्य स्थानमीप्सितं दण्डयाः किं कारिणः सर्वे आहोश्वित कतिर्चिन्नृणाम् यमदूता ऊचुः वेदप्रणिहितो धर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायणः साक्षाय स्वयंभूः इति शुश्रुम येन स्वधाम्यमी भावा रजः सत्त्वतमो मया गुणनाम क्रियारूपैः विभाव्यन्ते यथा तथं सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याः निदिशः कं कुः स्वयं धर्मेति ह्येते दैहस्य साक्षिणः एतैर्धर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानघाः कारिणां गुणसङ्गोऽस्ति देहवान् नाह्यकर्मकृत् येन यावान् यथा धर्मो वेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वै यथेह देव प्रवराः त्रैविध्यम् उपलभ्यते भूतेषु गुणवैचित्र्यात् तथान्यत्रानुमीयते वर्तमानोऽन्ययोः कालो गुणाभिज्ञापको यथा एवं जन्मान्ययोरेतद् धर्माधर्मनिदर्शनं मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवान् जः यथाज्ञस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वम् अपरं नष्टजन्मस्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन्द्रेण स्वयं सप्तदशोऽश्नुते तदेतत् षोडशकलं लिङ्गं शक्तित्रयं महत् धत्तेऽनुसंसृतिं पुंसि भयार्तिदां तेः यज्ञोजितषड्वर्गो निच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यते न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत कार्यते ह्यवशः कर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तम् अव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत् स एव न चिराद् ईश सङ्गाद् विलीयते अयं हि श्रुतसम्पन्नः शीलव्रतगुणालयः धृतव्रतो मृदुर्दान्तः सत्यवान् मन्त्रविच्छुचिः गुर्वग्न अतिथिवृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृत्साधुः निर्मितवागनसूयकः एकदासौ वनं यातः
पितृसन्देशकृद्विजः आदाय तत् आवृत्तः फलपुष्पसमित्कुशान् ददर्श कामिनं कञ्चित् शूद्रं सह भुजिष्यया पीत्वा च मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विश्लथन्निव्या व्यपेतं निरपत्रपं क्रीडन्तम् अनुगायन्तं हसन्तम् अनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगाम हृच्छैवशं सहसैव विमोहितः स्तम्भयन् आत्मानात्मानं यावत् सत्त्वं यथा श्रुतं न शशाक समाधातुं मनोमदनवेपितं तन्निमित्तस्मरव्याज ग्रहग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्माद् विररामः तामेव तोषयामास पितॄणार्थेन यावता ग्राम्यैर्मनोरमैकामैः प्रसीदेत यथा तथा विप्रां स्वभार्यां प्रौढां कुले महति लम्भितां विससर्जा चिरात् पापः स्वैरिण्यापाङ्विदधेः यतस्ततश्चोपि निन्ये न्यायतो धनं बभारास्याः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यदसौ शास्त्रम् उल्लङ्घ्य स्वैरचार्यातिगर्हिताः अवर्तत चिरं कालम् अघायुः अशुचिर्मलात् तत एनं दण्डपाणेः सकाशं कृतकिल्बिषं नेष्यामो कृतनिर्वेशं यत्र दण्डेन शुद्धयति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिल उपाख्याने प्रथमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।